विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कम् संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कम् संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कम् संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कम् संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कम् संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कम् संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कम् संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कम् संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कम् संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः। स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः। विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरश्चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान्। विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः।